नववादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। संभल हिंसा प्रकरणे आरोपिणः सांसदस्य जियाउर रहमान बर्क इत्येतस्य समस्याः समेधिताः। परिपृच्छार्थं विशेषान्वीक्षणदलेन प्रदत्तं पत्रं। बर्क इत्येषः उक्तवान् अन्वेषणे करिष्यति पूर्णं सहयोगम्। बिहार राज्ये निर्वाचनात् प्राक् अद्य दिल्ल्यां राष्ट्रिय जनतान्त्रिक संयुतेः उपवेशनम्। भाजपा इति दलस्य अध्यक्षः जेपी नड्डाः अथ घटकदलानाम् अनेके वरिष्ठाः नेतारः समन्विताः भविष्यन्ति भाजपा इति दलस्य नेतुः संजय जायसवालस्य गृहे। वक्फ संशोधन विधेयक विषये अद्य सांसदाः सूचयिष्यन्ते। जेपीसी इत्येतस्य प्रमुखः जगदम्बिका पाल इत्येषः विधेयकविषयम् उपस्थापयेत्। एतस्मिन् सत्रे एव विधेयकोपस्थापनार्थं सज्जमस्ति प्रशासनम्। गोवा विधानसभायाम् एसटी इति प्रतिनिधित्वं समेत्य त्रिभुवन सहकारी विश्वविद्यालय विधेयकम् अद्य लोकसभायां भवेत् उपस्थापितम्। राज्यसभायां तावत् बैंक विधि संशोधन विधेयकस्य अभ्युपगमनार्थं प्रयासः। अपि च कालासागर इति कृष्णसागरे सैन्याक्रमणावरोधनमुद्दिश्य सहमतं रूस यूक्रेन इति देशद्वयम्। संयुक्तराज्यामेरिका देशेन कथितं यत् युद्धावसानं यावत् शान्तिवार्तायां भविष्यति बलम्। वार्ताः विस्तरेण। संभलस्थलस्य शाही जामा मस्जिद हिंसा प्रकरणे समाजवादी पार्टीति दलस्य सांसदाय जिया उर रहमान बर्क इत्येतस्मै एसआईटी इति विशिष्टान्वेषणदलेन परिपृच्छा परं पत्रं प्रदत्तवान्। बर्क इत्येषः उक्तवान् यत् मया धारायाः 35(3) इत्येतस्य अन्तर्गतं पत्रं प्राप्तमस्ति। यतोहि अहम् एतस्य देशस्य नागरिकः अथ सांसदः अस्मि, अतः अन्वीक्षणावधौ पूर्णतया सहयोगं करिष्यामि इति आरक्षिबलाय आश्वासनं प्रदत्तवान्। अवधेयं यत् गते वर्षे नवेम्बर् मासस्य 24 दिनाङ्के जामा मस्जिद इति स्थलस्य सर्वेक्षणावधौ संभलस्थले हिंसा आचरितं गता आसीत्। हिंसा प्रकरणे पञ्जीकृतासु याचिकासु संभलस्थलस्य सांसदः बर्क इत्येषः अपि आरोपित्वेन अस्ति। जो नोटिस दिया गया है सेक्शन 35(3) के तहत वो रिसीव कर लिया है और माननीय हाई कोर्ट के आदेश अनुसार जो विवेचना की है उसमें पुलिस ने सहयोग के लिए कहा। तो मैंने जाहिर सी बात है, मैं इस देश का नागरिक हूँ, सांसद भी हूँ, तो मैंने उनको ये विश्वास दिलाया जो भी जांच में सहयोग की जरूरत पड़ेगी मैं पूरा सहयोग करूँगा और जो था मैंने उनको नोटिस को रिसीव कर लिया है। बिहार विधानसभा निर्वाचनम् उद्दिश्य गतिविधयः तीव्राः जायन्ते। बिहार राज्ये निर्वाचनात् प्राक् अद्य दिल्ल्यां राष्ट्रिय जनतान्त्रिक संयुतेः उपवेशनं समाचरितं स्यात्। अत्र उपवेशने भाजपा इति दलस्य अध्यक्षः जेपी नड्डाः अथ घटकदलानाम् अनेके नेतारः भाजपा इति दलस्य नेतुः संजय जायसवालस्य गृहे समन्विताः भविष्यन्ति। अत्र उपवेशने आगामिनं निर्वाचनमुद्दिश्य दिशानिर्देशाः निर्धारिताः भविष्यन्ति। एषा मन्त्रणा गृहमन्त्रिणः अमितशाहस्य बिहारराज्यस्य यात्रायाः पूर्वं समाचर्यमाणा अस्ति। ध्येयं यत् अमितशाहः मार्च मासस्य 29 दिनाङ्के बिहारराज्यं गमिष्यति इति सूच्यते। संसदि वक्फ संशोधन विधेयकस्य अभ्युपगमनात् पूर्वं तावत् सांसदानाम् उपवेशनम् अद्य आकारितमस्ति। एतस्मिन् हि उपवेशने वक्फ संशोधन विधेयके विस्तारपूर्वकं चर्चा भवेत्। वक्फ संशोधन विधेयकार्थं संरचितायाः संयुक्त संसदीय समितेः अध्यक्षः जगदम्बिका पाल इत्येषः उपवेशने विधेयकविषये सूक्ष्मविषयान् अपि ख्यापयेत्। वस्तुतः प्रशासनम् एतस्मिन्नेव सत्रे वक्फ संशोधन विधेयकम् उपस्थापयितुं सज्जतां कुरुते। एतस्मिन्नेव विषये सांसदाः अद्य ख्यापयिष्यन्ते इति अवधेयम्।
संसदि अर्थसंकल्पसत्रं प्रवर्तमानमस्ति। गतदिने च लोकसभायां वित्तविधेयकम् अभ्युपगतम्। वित्तमन्त्रिपदासीना निर्मला सीतारमण वर्या अर्थसंकल्पपत्रेण सम्बद्धानां विविधप्रश्नानां सविस्तरम् उत्तराणि उपस्थापितवती। कैश्चित् विपक्षिदलीयैः नेतृभिः मनरेगा इत्येतदर्थम् आवण्टितराशिविषये अपि प्रश्नाः कृताः। परं प्रशासनपक्षतः सर्वविषयेषु स्थितेः स्पष्टता सदने उपस्थापितं गता। वित्तमन्त्रिपदासीना एतस्मिन् क्रमे अर्थसंकल्पपत्रस्य लाभान् परिगणितवती। एतन्मध्ये एव तृणमूल कांग्रेस इति दलस्य सांसदः कल्याण बैनर्जी इत्येषः कृषिमन्त्रिणम् आलक्ष्य विवादितं कथनं प्रकाशयन्, यस्य अनन्तरं सदने कोलाहलः सञ्जातः। अथ भाजपादलेन असौ क्षमायाचनार्थं पृष्टः अस्ति। सच्चाई तो यह है कि पश्चिम बंगाल में जनता के साथ वो नाइंसाफी कर रहे हैं। प्रधानमंत्री मोदी जी का सपना है सबका साथ, सबका विकास, सबका विश्वास, सबके प्रयास के मूल मंत्र के आधार पर जो वो काम कर रहे हैं, और वो आज भेदभाव का झूठा आरोप लगा रहे हैं, गलत है। और शिवराज सिंह जी की ये अपशब्दों का जो प्रयोग किया निंदनीय, चिंतनीय है और उनको माफी मांगनी चाहिए। अद्य तावत् लोकसभायां त्रिभुवन सहकारी विश्वविद्यालय विधेयकम् अथ गोवा विधानसभा निर्वाचन क्षेत्रेषु अनुसूचित जनजातीनां प्रतिनिध्य समायोजन विधेयकं विचारार्थं पारितं कर्तुं च उपस्थापिते भवेताम्। राज्यसभायां तावत् आपदा प्रबंधन संशोधन विधेयकं ह्यः अभ्युपगतम्। एतस्य विधेयकस्य विषये केन्द्रीय गृहमन्त्रिणा अमितशाहेन सविस्तरं सदनं ख्यापितम्। अनेन माध्यमेन आपदा प्रबंधन क्षेत्रे कार्यरतानां प्राधिकरणानां समितीनां च भूमिकाः इतोपि स्पष्टीकृताः सन्ति। देशे च आपदा विषये आपदा समये उत्कृष्ट सुरक्षाः यथा भवेयुः तथा अत्र सुनिश्चितम् अस्ति। राज्यसभायां ह्यः स्वास्थ्य मंत्रालय संबद्धानाम् अनेकेषां प्रश्नानाम् उत्तराणि स्वास्थ्यमन्त्री उपस्थापितवान्। अपरत्र अद्य राज्यसभायां वित्तकोश विधि संशोधन विधेयकम् अथ विमान वस्तुषु हितसंरक्षण विधेयकं विचाराय अभ्युपगमनाय च उपस्थापिते भवेताम्। अथ च लोकसभायां पारितं गतेषु विधेयकेषु अपि विमर्शः उच्चसदने भवेत्। दिल्ल्यां मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्येषा ह्यः विधानसभायां तत्प्रशासनस्य प्रथमम् अर्थसंकल्पपत्रम् उपस्थापितवती। असौ उक्तवती यत् दिल्ली प्रशासनं विकसितं कर्तुम् अर्थसंकल्पपत्रम् एतत् उपस्थापितम्। अर्थसंकल्पपत्रस्य प्रस्तुतिक्रमे रेखा गुप्ता इत्येषा एतदपि कथितवती यत् विगतेषु 10 वर्षेषु विकासः तत्र प्रत्येकस्मिन् निकषे दिल्ल्याम् असफलः एव सञ्जातः। स्वास्थ्य सुविधानामपि अत्र दयनीया स्थितिः अवर्तत इति। 1 लक्ष कोटि रूप्यकात्मकम् अर्थसंकल्पपत्रं तत्र उपस्थापितं गतम्। दिल्ली मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्येषा विधानसभायां विशिष्टं कथनम् उपस्थापितवती। असौ उक्तवती यत् विगतप्रशासनेन रोहिङ्ग्याः अथ बाङ्ग्लादेशवासिनः व्यवस्थायाः अङ्गभूताः कर्तुं यतितम्। परम् अधुना योजनानां लाभः तेभ्यः एव प्रदास्यते ये दिल्ल्याः नागरिकाः सन्ति। असौ संसूचितवती यत् सर्वेषां योजना लाभार्थिनां सत्यापनं दिल्ली प्रशासनं शीघ्रमेव कारयेत् इति। जॉर्डन देशस्य अम्मान स्थले अनुवर्तमानायाम् ऐषमः एशिया मल्लक्रीडा चैम्पियनशिप प्रतियोगितायां पूर्वः विजेता सुनीलकुमारः मंगलवासरे भारताय पदकार्जनप्रापणं प्रारब्धवान्। असौ ग्रीको रोमन इति स्पर्धायां 87 किलोग्राम भारवर्गीये तजाकिस्तान देशस्य क्रीडकं पराजित्य कांस्यपदकं प्राप्तवान्। संभलस्थले जुनाबईति आरक्षिस्थात्र क्षेत्रे
मार्च मासस्य 10 दिनाङ्के निर्वाचनपरे विवादप्रकरणे भारतीय जनता पार्टीति दलस्य नेतुः गुल्फाम सिंह यादवस्य हत्या सञ्जाता आसीत्। एतस्मिन् प्रकरणे आरक्षिभिः गतदिने 6 जनाः निगडिताः आसन्। आरक्ष्यधीक्षकः कृष्णकुमारः बिश्नोई उक्तवान् यत् निर्वाचनपरं विवादम् अवलम्ब्य सपा ब्लॉक इति प्रमुखस्य रवि यादवस्य पिता महेश यादवः 6 हत्याकर्मिभ्यः 5 लक्षरूप्यकाणि प्रदत्तवान् आसीत्। ततः परं गुल्फाम सिंह यादवस्य सूच्यौषधमाध्यमेन हत्या जाता। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।